सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अम्भस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंसि समनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुंसं च विचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं कञ्च दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतीतो येन जीवान्व्यचसर्जभूम्याम् यदोषधीभिः पुरुषान् पशुभिश्च विवेश भूतानि चराचराणि अतः परन्नान्यदनीयसगुंसि परात्परं यन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेवर्तं तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनां इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः तदेवाग्न्यस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापस्स प्रजापतिः सर्वे निमेषा जज्ञिरे विद्युतः पुरुषादधि कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुघे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्न तिर्यञ्चन्न मध्ये परिजग्रभत् न तस्येषे कश्चन तस्य नाम महद्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसाभिक्लिप्तो य एनं विदुरमृतास्ते भवन्ति अध्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रदिशो नु सर्वाः पूर्वो हि जातः सवु गर्भे अन्तः स विजायमानः स जनिष्यमाणः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्बाहुभ्यान्नमति सम्पतत्रैर्द्यावः पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वभुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन्निदगुंसं च विचैकगुंस ओतः प्रोतश्च विभुः प्रजासु प्रतद्भोचे अमृतं नु विद्वान् गन्धर्वो नाम निहितं गुहासु त्रीणि पदानि हिता गुहासु यस्तद्वेद सवितुः पिता सत् स नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा
यत्र देवा अमृतमानसानास्त्रिति ये धामान्यभ्यैरयन्त परिद्यावा पृथिवी यन्ति सद्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तं विततं विचृत्य तदपश्यत्तदभवत् प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्यात्मनात्मानमभिसंबभूव सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् सनिं मेधामयाशिषम् उद्दीप्यस्वजातवेदोपघ्नन्निरृतिं मम पशुभिश्च मह्यमावह जीवनं च दिशो दिश मानो हिगुंसे जातवेदो गामस्वं पुरुषं जगत् अबिभ्रदग्न आगहि श्रिया मा परिपातया पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णतग्युष्ट्राय धीमहि तन्नो नारसिगुंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दूर्वा दुःस्वप्ननाशनी काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेमह विषावयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व माम् पते पते भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना मृत्तिके हन मे पापं यन्मया दुष्कृतं कृतं मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम्
मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्नुद मृत्तिके तया हतेन पापेन गच्छामि परमां गतिम् यत इन्द्र भयामहे ततो नो अभयं कृधि मघवं चक्धित वतन्न ऊतये विद्विषो विमृधो जहि स्वस्ति न विशस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु न स्वस्तिधा अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु आपान्तमन्युस्त्रिपलप्रभर्माधुनिश्चिमी वाञ्छर्मागुमृजीषी सोमो विश्वान्यतसावनानि नार्वागिन्द्रम् प्रतिमानानि देभुः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेन आवह समुद्निया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवः श्योना पृथिविभवा नृक्षरा निवेशनी यच्छानः शर्म सप्रथाः गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्करीषिणी ईश्वरीकुं सर्वभूतानान्तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाश्छन्दोभिरिमाल्लोकाननपजय्यमभ्यजयन् महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि सोमानग्स्वरणं कृणुहि ब्रह्मणस्पते कक्षीवन्तय औषिजम् शरीरं यज्ञशमलङ्कुशीदं तस्मिन् छेदतु योऽस्मान् द्वेष्टि चरणं पवित्रं विततं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अतिपाप्मानमरातिं तरेम सजोषा इन्द्रसगनो मरुद्भिः सोमं पिबवृत्रहंशूरविद्वान् जहि शत्रुगुम्रपमृधो नुदस्वाथा भयं कृणुहि विश्वतो नः सुमित्रा न आपपोषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्योऽस्मान् द्वेष्टियं च वयं द्विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षया यजिन्वथ आपो जनयथा च नः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽद्भ्यः यदपां क्रूरं यदमेध्यं यदशान्तं तदपगच्छतात् अत्याशनादतीपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्शतु
सोहम पापो विरजो निर्मुक्तो मुक्त किल्बिषः नाकस्य पृष्ठमारुह्य गच्छेद् ब्रह्म स लोकतां यश्चाप्सु वरुणः स पुनात्मघमर्षणः इमं मे गंगे यमुने सरस्वति श्रुतुधृस्तो मगुंस च तापरुष्णिया असिग्निया मरुद्रुधे वितस्तयार्जीकीये शृणुह्या सुषोमया ऋतं च सत्यं चाभिद्धा तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्राधर्णवा दधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चंद्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो सुवः यत्पृथिव्यागुं रजस्वमान्तरिक्षे विरोदसी इमागिस्तदापो वरुणः पुनात्मघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्मघमर्षणः येष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयकुं सज्ञश्रुतकुं सुवः स नः सुवः सगुं शिशाधी आर्ध्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णीस्तेनो भ्रूणः गुरुतल्पगः वरुणोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रबदन्ति धीराः आक्रान्समुद्रः प्रथमे विधर्मं जनयन् प्रजाभुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत्सोमो वावृधे सुवान इन्दुः जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गां देवी गुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुला न पूर्वी भवतोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यं धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृह्णानो अस्माकं बोध्यभिता तनूना प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ता भूर
वरन्न मग्नये पृथिव्यै स्वाहा भुवोन्नं वायवेन्तरिक्षाय स्वाहा सुवरन्नमादित्याय दिवे स्वाहा भूर्भुवः सुवरन्नं चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः सुधा पितृभ्यो भूर्भुवः सुवरन्नमो भूरग्नये पृथिव्यै स्वाहा भुवो वायवेन्तरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवः सुवश्चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः सुधा पितृभ्यो भूर्भुवः सुवरग्नवो भूरग्नये च पृथिव्यै च महते च स्वाहा भुवो वायवे चान्तरिक्षाय च महते च स्वाहा सुवरादित्याय च दिवे च महते च स्वाहा भूर्भुवः सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवर्महरो पाहिनो अग्न एनसे स्वाहा पाहिनो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि शतक्रतो स्वाहा पाहिनो अग्न एकया पाह्युतद्वितीयया पाह्योर्जन् तृतीयया पाहि गीर्भिश्च दसृभिर्वसो स्वाहा यश्चन्दसामृषभो विश्वरूपश्चन्दोऽभ्यश्चन्दाग्स्य विवेश स चागुंशिक्यः पुरो वाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवश्चन्द ॐ नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूया संकर्णयो श्रुतं माच्योऽध्वं ममामुष्य ॐ ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोदमस्तपः समस्तपोदानन्तपो यज्ञं तपो भूर्भुवः सुवर्ब्रह्मैतदुपास्यैतत्तपः यथा वृक्षस्य सम्पुष्पितस्य दूराद्गन्धो वात्येवं पुण्यस्य कर्मणो दूराद्गन्धो वाति यथा सिधारां कर्ते वहितामवक्रामे यद्युवे युवे हवा विह्वयिष्यामि कर्तं पतिष्यामीत्येवमृतादात्मानं जुगुप्सेत् अनोरणीयान्महतो महीयानात्मा गुहायान्निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुः प्रसादान्महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान्निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्माच्छन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाच्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणाम् श्येनो गृध्रा नागस्वधितिर्वना नागुं सोमः पवित्रमत्येतिरेभन्ने अजामे काल्लोहित शुक्लकृष्णां बह्वीं प्रजाञ्जनयन्तीकुं स्वरूपाम् अजो ह्येको जुषमानो नुषेते जहात्येनां भुक्तभोगामजोऽन्यः अगुंसशुचिषद्वसुरन्तरिक्षसद्धोत वेदिषदतिथिर्दुरो नसत्
ृषद्वरसधृतसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहत् घृतं मिमिक्षिरे घृतमस्य यो निर्घृते श्रुतो घृतमुवस्य धाम अनुष्वधमावहमादयस्व स्वाहा कृतं वृषभवक्षि हव्यम् समुद्रादोर्मिर्मधुमागुम्बुदारदुपागुंशुना सममृतत्वमानटे घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानामृतस्य नाभिः वयं नाम प्रब्रवाम घृतेनास्मिन् यज्ञे धारयामानमोभिः उपब्रह्माशृणवच्छस्य मानं चतुःशृङ्गो वमेद्गौरयेतत् चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा मद्धो वृषभो रोरवेति महो देवो मर्त्यागुम् आमिवेश त्रिधा हितं पनिभिर्गुह्यमानं गविदेवासो घृतमन्वविन्दन् इन्द्रयेकगं सूर्ययेकं जजानवेणादेकग्स्वधया निष्टतक्षुः यो देवानां प्रथमं पुरस्ताद्विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानकं स नो देवः शुभया स्मृत्या संयुनक्तु यस्मात् परं नापरमस्ति किञ्चित् यस्मान्नानीयो न ज्यायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्येकस्ते नेदं पूर्णं पुरुषेण सर्वम् न कर्मणा न प्रजया धने न त्यागे नैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परा अन्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रं विपापं परमेष्मभूतं यत्पुण्डरीकं पुरमध्यसग्स्थम् तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधोनिष्ट्या वितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत्
संततगुं शिलाभिस्तुलंबत्या कोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोग्रभग् विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधशायी रश्मयस्तस्य संतता संतापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद् विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वीपीताभास्वत्यनुपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलं तपति तत्र तारचस्तदृचा मण्डलगुं सरुचाल्लोकोत्थय एष एतस्मिन्मण्डलेऽर्चिर्दीप्यते तानि सामानि ससाम्लाल्लोकोत्थय एष एतस्मिन्मण्डलेऽर्चिषि पुरुषस्तानि यजुगुंषि स यजुषा मण्डलगुं स यजुषाल्लोकः सैषात् त्रय्येव विद्यातपति य एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो बलं यशश्चक्षुश्रोत्रमात्मा मनो मन्युर्मनुर्मृत्युः सत्यो मित्रो वायुराकाशः प्राणो लोकपालः कः किङ्कं तत्सत्यमन्नममृतो जीवो विश्वः कतमः स्वयम्भो ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर्ब्रह्मणः सायुज्यगुंस लोकतामाप्नोत्येतासामेव देवता नागुंसायुज्यगुंसार्ष्टितागुं समानलोकतामाप्नोति य एवं वेदेत्युपनिषत् निधनपतये नमः निधनपतांतिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्यसूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्त्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः
अघोरे एभ्यो च घोरे एभ्यो घोर घोरतरे भ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्र रूपे भ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतुं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु कद्रुद्राय प्रचेतसे मीढुष्टमायतव्यसे वोचे वसन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वैकङ्कत्यग्निहोत्र हवणी भवति प्रत्येवास्त्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै कृणुष्वपाज इति पञ्च अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषागुं सर्वभूतानां माता मेदिनी महता मही सावित्री गायत्री जगत्युर्वी पृथ्वी बहुला विश्वा भूता कतमा काया सा सत्येत्यमृतेति वसिष्ठः आपो वा इदगुं सर्वं विश्वभूतान्यापः प्राण वा आपः पशव आपोऽन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापः सत्यमापः सर्वदेवता आपो भूर्भुवः सुवराप आपः पुनन्तु पृथिवीं पृथिवी पूता पुनातु मा पुनन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु मा यदुच्छिष्टमभोऽज्यङ्गद्वा दुश्चरितं मम सर्वं पुनन्तु मामापो सतां च प्रतिग्रहग्स्वाहा अग्निश्च मामन्यश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदह्ना पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या अहस्तदवलुम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सत्ये ज्योतिषि जुहोमि स्वाहा सूर्यश्च मामन्यश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्रिया पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या रात्रिस्तदवलम्पतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सूर्ये ज्योतिषि जुहोमि स्वाहा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्मजित्यार्षम् गायत्रं छन्दं परमात्मं सरूपं
सायुज्यं विनियोगं आयातु वरदा देवी अक्षरं ब्रह्म संमितं गायत्री इं छन्दसां मातेदं ब्रह्म जुषस्वमे कदन्हात् कुरुते पापं तदन्हात् प्रतिमुच्यते यद्रात्रियात् कुरुते पापं तद्रात्रियात् प्रतिमुच्यते सर्ववर्णे महादेवि संध्या विद्ये सरस्वती ओजोसि सहोसि बलमसि भ्राजोसि देवानां धामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरों गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीनावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्रऋषिः सविता देवता ग्निर्मुखं ब्रह्मा शिरो विष्णुर्हृदयगुं रुद्रशिखा पृथिवी योनिः प्राणापानव्याणो दानसमाना सप्राणा श्वेतवर्णा साङ्ख्यायन सगोत्रा गायत्री चतुर्विगुं सत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छ देवि यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता आजुः पृथिव्यां द्रविणं ब्रह्म वर्चसं मह्यं दत्त्वा प्रजातुं ब्रह्मलोकम् घृणिस्तोर्य आदित्यो न प्रभावात्यक्षरम् मधुक्षरन्ति तद्रसम् सत्यं वै तद्रसमापो ज्योतिरसोमृतं ब्रह्म भोर्भुवस्तु वरो ब्रह्म मे तु मा मधु मे तु मा ब्रह्ममेव मधु मे तु मा यास्ते सोम प्रजावत्सोऽभिजो अहम् दुःस्वप्नहं दुरुषः यास्ते सोम प्राणागस्तान् जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्म हत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अज्ञानो देवसवितः प्रजावत्सावी सौभगम् परा दुःस्वप्नियगुं सुवा विश्वानि देवसवितद्दुरितानि परा सुवा यद्भद्रं तन्मासुवा मधुवातारतायते मधुक्षरं ति सिन्धवः माध्वीर्नस्तन्तोषधीः मधुनक्तमुतोजसि मधुमत्तार्थिवगुं व्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सौर्यः माध्वीर्गावो भवन्तु नः यदि मन्त्रसुपर्णमयाचितं ब्राह्मणाय दद्यात्
भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्रा नागस्वधितिर्वना नागुंसो मः पवित्रमत्येतिरेभन्ने अगुंसस्सुष्टिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसत् नृषद्वरसदृतसद्व्योमसदब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत् ऋचेत्वा रुचेत्वा समिच्छ्रवन्ति सरितो नधेनाः अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशीमी हिरण्ययो वेतसो मध्य आसाम् तस्मिन्सुपर्णो मधुकृत्कुलागे भजन्नास्ते मधुदेवताभ्यः तस्यासते हरयः सप्ततीरे स्वधां दुहाना अमृतस्य धारा यजिदं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ मेधा देवी दुषमाना न आगा विश्वाचि भद्रा तु मनस्यमाना त्वया जुष्टा नुदमाना दुरुक्ता अन् बृहद्वदेम विदथे सुवीराः त्वया जुष्ट ऋचिर्भवति देवि त्वया ब्रह्मा गतस्त्रीरुतत्वया त्वया दुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां म इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा अप्सरासु च मेधा गन्धर्वेषु चयन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषतागुस्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामां मेधा सुप्रतीका जुषन्ताम् मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्रयिन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु अपैतु मृत्युरमृतं न आगन्वैव स्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्चीयतागं रजस्तचतां नश्चीपतिः परं मृत्यो अनुपरे हि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते एब्रवीमि वानः प्रजागं मृदिशोभोत वीरान् सातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योऽस्त्रायतां पात्वगुं हतो जोग्जीवा जरामशीमहि अमुत्र भूया दध यद्यमश्च बृहस्पते अभिषस्ते रमुञ्चः
मृत्यौ हतामश्विना मृत्युमस्मात् देवानामग्ने भिषजा शचीभिः हरिगं हरन्तमनुगन्ति देवा विश्वस्तेषानं वृषभं मतीदा ब्रह्म सरूपमनुमेदमागादयनं मा विवधेर्विक्रमस्व शल्कैरग्निमिन्धान उभो लोकौ सने वहम् उभयोर्लोकयोरुद्भाति मृत्युं तराम्यहम् मा चिदो मृत्यो वावधीर्मा मे बलं विवृहो मा प्रमोषीः प्रजां मा मे रेरिष आजुरुग्रनृचक्षसंता हविषा विधेम मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधेस्पितरं मोत मातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तो केतनगे मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते प्रजापते न त्वदेतान्यो विश्वा जाता निपरिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञस्यामपतयोरजीना स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु नः स्वस्तिधा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् येते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञश्च मायजा सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा देवकृतस्यै न सोमयजनमसि स्वाहा मनुष्य कृतस्यै न सोमयजनमसि स्वाहा पितृकृतस्यै न सोमयजनमसि स्वाहा आत्मकृतस्यै न सोमयजनमसि स्वाहा अन्यकृतस्यै न सोमयजनमसि स्वाहा अस्मत्कृतस्यै न सोमयजनमसि स्वाहा यद्दिवाचनक्तं चैनश्च कृमतस्य वयजनमसि स्वाहा यत्स्वपन्तश्च जाग्रतश्चैनश्च कृमतस्य वयजनमसि स्वाहा यत्सुषुप्तश्च जाग्रतश्चैनश्च कृमतस्य वयजनमसि स्वाहा यद्विद्वागंसश्च विद्वागंसश्चैनश्च कृमतस्य वयजनमसि स्वाहा येन स येन सो वयजनमसि स्वाहा यद्वो देवाश्च कृमजिह्वजा गुरुमनसो वा प्रयुते देवहेडनम् अरावाजो नो अभिदुच्छुनायते तस्मिन् तदेनो वसवो निधेतन स्वाहा कामोकार्षी इं नमो नमः कामोकार्षी कामः करोति नाहं करोमि कामः कर्ता नाहं कर्ता कामः कारयिता नाहं कारयिता एष ते कामकामाय स्वाहा मन्युरकार्षी इं नमो नमः मन्युरकार्षीन् मन्युः करोति नाहं करोमि मन्युः कर्ता नाहं कर्ता मन्युः कारयिता नाहं कारयिता एष ते मन्यो मन्यवे स्वाहा तिलाञ्जुहोमि सरसागं सपिष्टान् गन्धार मम चित्ते रमन्तु स्वाहा कावो हिरण्यं धनमन्नपानगं सर्वेषा गृष्टिगैः स्वाहा
श्रियं च लक्ष्मीं च पुष्टिं च कीर्तिं च नृण्यता ब्रह्मण्यं बहुपुत्रता श्रद्धा मेधे प्रजाः सन्ददातु स्वाहा तिलाः कृष्णास्तिलाश्वेतास्तिलास्तौम्यावशानुगाः तिलाः पुनन्तु मे पापं यत्किञ्चिद्दुरितं मयि स्वाहा चोरस्यान्नवश्राद्धं ब्रह्मा गुरुतल्पगः गोस्तेजगुं सुरापानं भ्रूणहत्यातिला शान्तिगुं शमयन्तु स्वाहा श्रीश्च लक्ष्मीश्च पुष्टिश्च कीर्तिं च नृण्यता ब्रह्मण्यं बहुपुत्रता श्रद्धा मेधे प्रज्ञा तु जातवेदस्तं ददातु स्वाहा प्राणापानव्यानोदानसमानामे शुद्धन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा वाङ्मनश्चक्षुःश्रोत्रजिह्वाघ्राणरेतो बुद्ध्या कोचिस्सङ्कल्पा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा त्वच्चर्ममागं सरुधिरमेदो मज्जास्नायवोऽस्थीनि मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा शिरः पाणिपादपार्श्वपृष्ठोरुदरजङ्घशिष्णोपस्थपायवो मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा उत्तिष्ठ पुरुषहरितपिङ्गललोहिताक्षिदेहि देहि ददापयिता मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा पृथिव्यापस्तेजो वायुराकाशा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा शब्दस्पर्शरूपरसगन्धा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा मनोवाक्कायकर्माणि मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा अव्यक्तभावैरहङ्कारैर्ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा अन्तरात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा परमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा क्षुधे स्वाहा क्षुत्पिपासाय स्वाहा दिविट्यै स्वाहा ऋग्विधानाय स्वाहा कशोत्काय स्वाहा क्षुत्पिपासामलं ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्नुदमे पाप्मानग्रः स्वाहा अन्नमय प्राणमय मनोमय विज्ञानमयमानन्दमयमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विपाप्मा भूया सग्गः स्वाहा अग्नये स्वाहा विश्वेभ्यो देवेभ्य स्वाहा ध्रुवाय भूमाय स्वाहा ध्रुवक्षितये स्वाहा अच्युतक्षितये स्वाहा अग्नये स्विष्टकृते स्वाहा धर्माय स्वाहा अधर्माय स्वाहा अद्भ्य स्वाहा
ओषधि वनस्पतिभ्य स्वाहा रक्षो देव जनेभ्य स्वाहा गृह्याभ्य स्वाहा अवसानेभ्य स्वाहा अवसानपतिभ्य स्वाहा सर्वभूतेभ्य स्वाहा कामाय स्वाहा अन्तरिक्षाय स्वाहा यदेजति जगति यच्च चेष्टति नाम्नो भागोऽयं नाम्ने स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्य स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा स्वधा पितृभ्य स्वाहा नमो रुद्राय पशुपतये स्वाहा देवेभ्य स्वाहा पितृभ्य स्वधास्तु भूतेभ्यो नमः मनुष्येभ्यो हन्ता प्रजापतये स्वाहा परमेष्ठिने स्वाहा यथा कोपश्चतधारस्सहस्रधारो अक्षितः एवा मे अस्तु धान्यगुं सहस्रधारमक्षितम् धनधान्ये स्वाहा ये भूताः प्रचदन्ति दिवानक्तं बलिमिच्छन्तो वितुदस्य प्रेष्याः तेभ्यो बलिं पुष्टिकामो हरामि मयि पुष्टिं पुष्टिपतिर्दधातु स्वाहा ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायाम् विश्वमूर्तिषु त्वं यज्ञस्तं वशत्कारस्तमिन्द्रस्तगुं रुद्रस्तं विष्णुस्तं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्तु वरो श्रद्धायाम् प्राणे निविष्टोऽमृतं जुहोमि श्रद्धायामपाने निविष्टोऽमृतं जुहोमि श्रद्धायाम् व्याने निविष्टोऽमृतं जुहोमि श्रद्धायामुदाने निविष्टोऽमृतं जुहोमि श्रद्धायागुं समाने निविष्टोऽमृतं जुहोमि ब्रह्मणि म आत्मामृतत्वाय अमृतोपस्तरणमसि श्रद्धायाम् प्राणे निविष्टोऽमृतं जुहोमि शिवो मा विषाप्रदाहाय प्राणाय स्वाहा श्रद्धायामपाने निविष्टोऽमृतं जुहोमि शिवो मा विषाप्रदाहाय अपानाय स्वाहा श्रद्धायाम् व्याने निविष्टोऽमृतं जुहोमि शिवो मा विषाप्रदाहाय व्यानाय स्वाहा श्रद्धायामुदाने निविष्टोऽमृतं जुहोमि शिवो मा विषाप्रदाहाय उदानाय स्वाहा श्रद्धायागुं समाने निविष्टोऽमृतं जुहोमि शिवो मा विषाप्रदाहाय
समानाय स्वाहा ब्रह्मणि महात्मामृतत्वाय अमृतापिधानमसि श्रद्धायाम् प्राणे निविष्टामृतगम् हुतम् प्राणमन्नेनाप्यायस्व श्रद्धायामपाने निविष्टामृतगम् हुतम् अपानमन्नेनाप्यायस्व श्रद्धायाम् व्याने निविष्टामृतगम् हुतम् व्यानमन्नेनाप्यायस्व श्रद्धायामुदाने निविष्टामृतगम् हुतम् उदानमन्नेनाप्यायस्व श्रद्धायागम् समाने निविष्टामृतगम् हुतम् समानमन्नेनाप्यायस्व अङ्गुष्ठमात्रः पुरुषोऽङ्गुष्ठम् च समाश्रितः ईशः सर्वस्य जगतः प्रभुः प्रीणाति विश्वभुग् वाङ्मासम् नसोः प्राणः अक्षोश्चक्षुः कर्णयोः श्रोत्रम् बाहुवोर्बलम् ऊरुवो रोजः अरिष्टा विश्वान्निङ्गानि तनोः तनुवा मे सह नमस्ते अस्तु मामाहि गुंसीः त्वयस्तु पर्णा उपसेदुरिन्द्रम् प्रिय मे धार्षजो नाधमानाः अपध्वाम् तमो अर्नुहि पोर्ध्य चक्षुर्मुग्ध्यस्माम् निधयेव बद्धान् प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनाप्यायस्व नमो रुद्राज विष्णवे मृत्युर्मे पाहि त्वमग्नेद्युभिस्त्वमाशु सुक्षणिस्त्वमध्यस्त्वमश्मनस्परी त्वम् मणेभ्यस्त्वमोषधीभ्यस्त्वम् नृणान्नृपते जायसे शुचिः शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्य धिमनुसन्तिष्ठस्वोपते यज्ञ नम उपते नम उपते नमः सत्यम् परम् परगुम् सत्यगुम् सत्येन न सुवर्गान् लोकाच्च वन्ते कदाचन सतागुम् हि सत्यम् तस्मात् सत्ये रमन्ते तप इति तपो नानसनात्परम् यद्धि परम् तपस्तद्दुद्धर्षम् तद्दुराधर्षम् तस्मात् तपसि रमन्ते दम इति नियतम् ब्रह्मचारिणस्तस्माद्दमे रमन्ते शम इत्यरण्ये मुन यस्तस्माच्छमे रमन्ते दानमिति सर्वाणि भूतानि प्रशगुंसन्ति दानान्नाति दुश्चरम् तस्माद्दाने रमन्ते धर्म इति धर्मेण सर्वमिदम् परिगृहीतम् धर्मान्नाति दुष्करम् तस्माद्धर्मे रमन्ते प्रजन इति भूयागुंसस्तस्माद्भूयिष्ठाः प्रजायन्ते तस्माद्भूयिष्ठाः प्रजनने रमन्ते अग्नय इत्याह तस्मादग्नय आधातव्या अग्निहोत्रमित्याह तस्मादग्निहोत्रे रमन्ते यज्ञ इति यज्ञो हि देवास्तस्माद्यज्ञे रमन्ते मानसमिति विद्वागुंसस्तस्माद्विद्वागुंस एव मानसे रमन्ते न्यास इति ब्रह्मा ब्रह्माय परः परो हि ब्रह्मातानि वा एतान्यवराणि परागुंसि न्यास एवात्यरे च यद्य एवं वेदेत्युपनिषत् राजापत्यो हारुण्यः सुपर्णेयः प्रजापतिम् पितरमुपससार किम् भगवन्तः परमम् वदन्तेति तस्मै प्रोवाच सत्येन वायुरावाति सत्येनादित्यो रोचते दिवि सत्यम् वाचः प्रतिष्ठा सत्ये सर्वम् प्रतिष्ठितम् तस्मात् सत्यम् परमम् वदन्ति तपसा देवा देवतामग्र आयन्तपसर्षयः सुवरन्व विन्दन्तप
तपसा सपत्नान् प्रणुदामाराथिस्तपसि सर्वं प्रतिष्ठितं तस्मात् तपः परमं वदन्ति दमेन दान्ताः किल्बिषमवधोन्वन्ति दमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानां दुराधर्षन्दमे सर्वं प्रतिष्ठितं तस्माद्दमः परमं वदन्ति शमेन शान्ताः शिवमाचरन्ति शमेन नाकं मुनयोन्बविन्दञ्छमो भूतानां दुराधर्षं क्षमे सर्वं प्रतिष्ठितं तस्माच्छमः परमं वदन्ति दानैयज्ञानाम्बरोथं दक्षिणालोके दातारगं सर्वभूतान्युपजीवन्ति दानेनारातिरपानुदन्त दानेन द्विषन्तो मित्रा भवन्ति दाने सर्वं प्रतिष्ठितं तस्माद्दानं परमं वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे सर्वं प्रतिष्ठितं तस्माद्धर्मं परमं वदन्ति प्रजननं वै प्रतिष्ठा लोके साधु प्रजायास्तन्तुं तन्वानः पितृणाम नृणो भवति तदेव तस्या अनृणं तस्मात् प्रजननं परमं वदन्त्यग्नयो वैत्रयी विद्यादेवया नः पन्थागार्हपत्यरकृथिवीरथन्तरमन्वाहार्यपचनं यजुरन्तरिक्षं वामदेव्यमाहवनीयः सामसुवर्गो लोको बृहत्तस्मादग्नीन् परमं वदन्त्यग्निहोत्रगं सायं प्रातर्गृहाणां निष्कृतिस्विष्टगं सुहृतं यज्ञक्रतूनां प्रायनगं सुवर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रं परमं वदन्ति यज्ञ इति यज्ञेन हि देवादिवङ्गता यज्ञेनासुरानपानुदन्त यज्ञेन द्विषन्तो मित्रा भवन्ति यज्ञे सर्वं प्रतिष्ठितं तस्माद्यज्ञं परमं वदन्ति मानसं वै प्राजापत्यं पवित्रं मानसेन मनसा साधु पश्यति मानसा ऋषयः प्रजा असृजन्त मानसे सर्वं प्रतिष्ठितं तस्मान्मानसं परमं वदन्ति न्यास इत्याहुर्मनीषिणो ब्रह्माणं ब्रह्मा विश्वः कतमस्वयम्बु प्रजापतिः संवत्सर इति संवत्सरोऽसावादित्यो य एष आदित्ये पुरुषः स परमेष्टे ब्रह्मात्मायाभिरादित्यस्तपतिरश्मिभिस्ताभिः पर्जन्यो वर्षधि पर्जन्येनौषधि वनस्पतयः प्रजायन्त ओषधि वनस्पतिभिरन्नं भवत्यन्नेन प्राणाः प्राणैर्बलं बलेन तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिश्शान्त्या चित्तं चित्तेन स्मृतिज्ञस्मृत्या स्मारज्ञस्मारेण विज्ञानं विज्ञानेनात्मानं वेदयति तस्मादन्नं तदन् सर्वान्येतानि ददात्यन्नात्प्राणा भवन्ति भूतानां प्राणैर्मनो मनसश्च विज्ञानं विज्ञानादानन्दो ब्रह्मयोनिः स वा एष पुरुषः पञ्चधा पञ्चात्मा येन सर्वमिदं प्रोतं पृथिवी चान्तरिक्षं च द्यौश्च दिशश्चावान्तरदिशाश्च स वै सर्वमिदं जगत्स स भूतगुं स भव्यं जिज्ञास क्लृप्तर्तजारयिष्ठा श्रद्धा सत्यो महस्वान् तपसो वरिष्ठा ज्ञात्वा तमेवं मनसा हृदा च भूयो न मृत्युमुपयाहि विद्वान् तस्मान्न्यासमेषां तपसामतिरिक्तबाहुर्वसुरण्वो विभोरसि प्राणे त्वमसि सन्धाता ब्रह्मन् त्वमसि विश्वधृत्ते जोदास्त्वमस्यग्निरसि वर्चोदास्त्वमसि सूर्यस्य द्युम्नोदास्त्वमसि चन्द्रमस उपयामगृहीतोऽसि ब्रह्मणे त्वामघस ओमित्यात्मानं युञ्जीतैतद्वै महोपनिषदं देवानां गुह्यं यदेवं वेद ब्रह्मणो महिमानमाप्नोति तस्माद्ब्रह्मणो महिमानमित्युपनिषत् तस्यैवं विदुषो यज्ञस्यात्मा यजमानः श्रद्धापत्नि
शरीरमिद्भमुरो वेदर्लोमानि बर्हिर्वेदशिखा हृदयेम्यूपः काम आज्यम् मन्यः पशुस्तपोऽग्निर्दमशमयिता दक्षिणा वाग्होता प्राणमुद्गाता चक्षुरध्वर्युर्मनो ब्रह्मा श्रोत्रमग्नेद्या बध्रियते स दीक्षा यदस्याति तद्धविर्यत्पिबति तदस्य सोमपानं यद्रमते तदुपसदो यत्संचरत्युपविशद्युत्तिष्ठते च स प्रवर्ग्यो यन्मुखं तदाहवनीयो या व्याहृतिराहुतिर्यदस्य विज्ञानं तज्जुहोति यत्सायं प्रातरत्यु तत्समिधं यत्प्रातर्मध्यं दिनकं सायं च तानि सवनानि ये अहोरात्रे ते दर्श पूर्णमासो ये अर्धमासाश्च मासाश्च ते चातुर्मास्यानि यर्तवस्ते पशुबन्धा ये संवत्सराश्च परिवत्सराश्च ते हर्गणाः सर्ववेद संवा एतच्छत्रं यन्मरणं तदवबृथ एतद्वै जरामर्यमग्निहोत्रगं सत्रं य एवं विद्वानुदगयने प्रमीयते देवानामेव महिमानं गत्वा दित्यस्य सायुज्यं गच्छत्यथयो दक्षिणे प्रमीयते पितृणामेव महिमानं गत्वा चन्द्रमसः सायुज्यगं स लोकतामाप्नोत्येतो वै सूर्या चन्द्रमसोर्महिमानौ ब्राह्मणो विद्वानभिजयति तस्माद् ब्रह्मणो महिमानमाप्नोति तस्माद् ब्रह्मणो महिमानमित्युपनिषत् सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ